अज्ञानमूलहरणं जन्मकर्म निवारकं ज्ञानवैराग्यसिद्ध्यर्थं गुरोः पादोदकं पिबेत्। गुरुपादोदकं पानं गुरोः उच्छिष्टभोजनं गुरुमूर्तिः सदा ध्यानं गुरोः नाम सदा जपः। स्वदेशिकस्य एव च नामकीर्तनं भवेत् अनन्तस्य शिवस्य कीर्तनं। स्वदेशिकस्य एव च नामचिन्तनं भवेत् अनन्तस्य शिवस्य चिन्तनम्। यत्पादाम्बुजरेणुर्वै कोऽपि संसारवारिधौ सेतुबन्धाय ते नाथं दैशिकं तम् उपास्महे। यत् अनुग्रहमात्रेण शोकमोहौ विनश्यतः तस्मै श्रीदेशिकेन्द्राय नमोऽस्तु परमात्मने। यस्मात् अनुग्रहं लब्ध्वा महत् अज्ञानम् उत्सृजेत् तस्मै श्रीदेशिकेन्द्राय नमः च अभीष्टसिद्धये। काशीक्षेत्रं निवासश्च जाह्नवी चरणोदकं गुरुः विश्वेश्वरः साक्षात् तारकं ब्रह्मनिश्चयः। गुरुसेवा गया प्रोक्ता देहः स्यात् अक्षयो वटः तत्पादं विष्णुपादं स्यात् तत्र दत्तमनः ततं। गुरुसेवा गया प्रोक्ता देहः स्यात् अक्षयो वटः तत्पादं विष्णुपादं स्यात् तत्र दत्तमनः ततं। गुरुवक्त्रे स्थितं ब्रह्म प्राप्यते तत्प्रसादतः गुरोः ध्यानं सदा कुर्यात् पुरुषं स्वैरिणी यथा।